सला दंडकमंडल जरा कट्या कैगुण्य रही जैलोक्य पालक ईश्वरय का मे समर्तावता रदारकपाइमां ब्रह्मानन्दं परमसुखदाम् केवलं ज्ञानमूर्ति द्वन्वादिता गगनसदृशं ग त्वमस्या लक्षम् एकाम् नित्यं विमलमचलम् सर्वभूतम् भावातीतं त्रिगुणरहितं सद्गुरु तं नमामि गुरोरब्रह्मा गुरोर विष्णो गुरुर देवो महेश्वर गुरु साक्षात् ब्रह्मा तस्मै श्री हरि ओम शास्त्र शिर्ष पुरुष शास्त्र सहस्रहस्री सद्गुरु स्वामी समर्थ महाराज राधेवता व्यो नमः अवानाते तुलसीपत्रं समर्पयामि ओ सद्गुरु स्वामी समर्थ महाराज राधेवता व्यो नमः आसनाते तुलसीपत्रं समर्पयामि ओ गुरु स्वामी समर्थ महाराज रा देवता व्यो नमः मृत स्नानं समर्पयामि गुरुजा स्नानान्तरेन शुद्धो जगत् स्नानं समरपयामि सकल पूजाते सर्वोच्चारारते कन्द पुष्पम समरपयामि शैशोच्चारारते प्रार्थना पूर्वक नमस्कारं करोमि ओ सामरुद्रा समिद्रा समपनि समवायो समसूर्या समचंद्रवास ब्रह्म पूर्वेश्वरम गरादि पूर्वोच्चारवणादि ततनन्दनम् अनुस्वारा परतरा हृदय रुचतम तारे नुचतम एक मनुस्वरूपम ककार पूर्वरूपम मकारो मध्यम रूपम अनुस्वार रूपम बिंदु रूपम नाद संधानम संधि सहित गणेश विद्या गण करो चेन संजा गणपति दैवता ओम गणपते नंताय विमे वक्र धुंडा धीमह तन्नो दंती प्रचोदयात् एकदंतम चतुरसम पाशमं कुशदानम्

सु यादो प्रकृते पुरुषात् परम् एवं दं स योगि योगिना परा नमो बृहत्पदे नमो गणपते नमो ब्रमत्पदे नमस्य स्थूलम्बोदराय एकदन्ताय विनाशिने शिवशूताय श्रीवर्दमूर्तये नमो नमः कीर्त गुणवासपासुरे पदा विचक्रमे वी विष्णु गर्व अदाय अतो धरवाणि धारयण विष्णु करमाणि पशयत यतो व्रतानि पस्पशे इन्द्र सयुजासका तद् विष्णु परमा बशयन्ति सूर्या देवि चक्षुरा ददम् तद्विभ्रासु विपण्यावो जागृवाच समेन्द्रते विष्णयत परमाबदम्

ं नमामि श्री सद्गुरु स्वामी समर्थमारा देवताभ्यो नमः कर्पूरनिरञ्जनं सङ्गर्षयामि ओ स्वामी प्रचोदयात् श्री सद्गुरु स्वामी समर्थ मारा देवताव्यो नमः मन्त्रपुष्पाञ्जलि समर्पयामि सद्गुरु स्वामी समर्थ मा रा नमः प्रातरा पूर्व नमस्कारं करोमि हरि ओं तत्स हरि ओं तत्स हरि ओं बत् श्री स्वामी समरत जय जय स्वामी समरत श्री स्वामी समरत जय जय स्वामी समरत